प्लीस् लैक्ण्ड् सब्स्क्रैब् टिनीशस् क्लासिक्स् देल् ओ श्रीपार्वती उवाच देवशङ्कर सर्वेश भक्तानां भयप्रद विज्ञप्तिं शृणुमेष शम्भो नराणां हितकारणम् ईश्वर उवाच वदप्रिये महाभागे भक्तानुग्रहकारिणी पार्वति उवाच देवदेवस्य दत्तस्य हृदयं ब्रूहि मे प्रभो सर्वारिष्टहरं पुण्यं जनानां मुक्तिमार्गदम् ईश्वर उवाच महाभागे हृदयं परमाद्भुतम् अस्य श्रीदत्तात्रेय हृदयस्तोत्रमन्त्रस्य श्रीभगवान् ईश्वरो ऋषिः अनुष्कुप्छन्दः श्रीचित्स्वरूपी दत्तात्रेयो देवता ्रीं शक्तिः क्रौं कीलकं ममाभीष्टदत्तप्रसादसिद्धर्थे जपे विनियोगः ध्यानं बालचन्द्रसुशुभे च किरीटे पुष्पहारमनियुक्तवक्षकं पीतवस्त्रपरिशोभितमद्धं प्रणमाम्यनुसूयोद्भवदत्तं दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारिणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् अत्रिपुत्रं महातेजं मुनिवन्द्यं जनार्दनं द्रां बीजं वरदं शुद्धं ह्रीं बीजं समन्वितं शरण्यं शाश्वतं युक्तं मायया च गुणान्वितम् त्रिगुणं त्रिगुणातीतं त्रियामापतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवाससं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलीप्ताङ्गं मायामुक्तं जगत्पतिं निर्गुणं च गुणोपेतं विश्वव्यापीनमीश्वरं ध्यात्वा देवमहात्मानं विश्ववन्द्यं प्रभुं गुरुम् किरीटकुण्डलाभ्यां च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्त्रं रुद्रम् इन्द्रादिवन्दितम् कलत्रं। च दिनेशमराधिपं योगिश देवदेवेश अब्जजन्मादिवन्दित नारायणविरूपा च दत्तात्रेया नमोऽस्तु ते अनन्तकमलाकान्त औदुम्बरस्थितप्रभो निरञ्जनमहायोगिं दत्तात्रेय नमोऽस्तु ते महाबाहो मुनिमने सर्वविद्याविशारद स्थावरं जङ्गमानां च दत्तात्रेय नमोऽस्तु ते ऐन्द्र्यां त्रातु महावीर्यो वन्यां प्रणवपूर्वकमुं याम्यां दत्तात्रयो रक्षेन्नैरत्यां भक्तवत्सलः प्रतीचां पातु योगीशो योगिनां हृदये स्थितः आनिल्यां वरदशम्भू कौबेर्यां जगतः प्रभुः एकाक्षरो महामन्त्रः सर्वमन्त्रेषु विसृतः अष्टाक्षरः सर्वसिद्धि सर्वतन्त्रेषु गोपितः ईशान्यां पातु मे रामो ऊर्ध्वं पातु महामुनिः षडक्षरो महामन्त्र पातु दस्ताज्जगत्पिता एवं पङ्क्तिदशो रक्षेद्यदुराजवरप्रदः अकारादिक्षकारान्तं सदा रक्षेद्विभुः स्वयम् आरिनाथस्य दत्तस्य हृदयं सर्वकामदं दत्तं दत्त पुनर्दत्तं यो वदे तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः या इदं पठते नित्यं हृदयं सर्वकामदम् पिशाच शाकिनीभूताडाकिनी शाकिनी तथा ब्रह्मराक्षसवेताला जोटिङ्गा बालभूतका गच्छन्ती पठनाद्देवी नात्रकार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेन्नरः जन्ममृत्युं च दुःखं च सुखं प्राप्नोति भक्तिमान् गोपनीयप्रयत्नेन जननीजारवत्प्रिये न देयं दुरह्रथे स्तोत्रं हृदयाख्यं च भामिनी गुरुभक्ताय दातव्यम् अन्यथा न प्रकाशयेत् तव स्नेहाच्च कथितं भक्तिं ज्ञात्वा मया शुभे दत्तात्रेयस्य कृपया समवेदीर्घमायुकः इति श्रीरुद्रयामले शिवपार्वतिसंवादे दत्तरधयस्तोत्रम् सम्पूर्णम्